తాకట్లో ఉన్న బంగారాన్ని విడిపించి ఆ రోజున మార్కెట్ ధర కట్టి మిగిలిన డబ్బును మీకు అందిస్తుంది కొమ్మూరి గోల్డ్. पार्वतीप्रियपुत्राय पूर्वा सन्ध्या प्रवर्तते। उत्तिष्ठ गजराजस्य कर्तव्यं लोकपालनम्। पार्वतीप्रियपुत्राय पूर्वा सन्ध्या प्रवर्तते। उत्तिष्ठ गजराजस्य कर्तव्यं लोकपालनम्। उत्तिष्ठोत्तिष्ठ विघ्नेश उत्तिष्ठ गणनायक उत्तिष्ठ गिरिजापुत्र जगतां मङ्गलं कुरु। श्रीकाणिपाकवरसिद्धिविनायकत्वं प्रीत्याद्य जागृहि कुरु प्रियमङ्गलानि। त्रैलोक्यरक्षणकराणि महोज्ज्वलानि श्रीमद्विनायक विभो तव सुप्रभातम्। श्रीमद्विहारपुरवास शिवात्मजाता कूपोद्भवाद्भुतविलास स्वयंभूमूर्ते श्रीदेव शङ्खलिखिताश्रितपादपद्मा श्रीमद्विनायक विभो तव सुप्रभातम्। श्रीनारिकेळवनशोभितपुष्टिगात्र क्षीराब्धिषिक्तशुभविग्रहतत्त्वमूर्ते दिव्याङ्गमूषिकसुवाहनमोदरूप श्रीमद्विनायक विभो तव सुप्रभातम्। श्रीकाणिपाकवरभूतलवासतुष्ट हे आदिपूज्य अरुणारुणभानुतेज प्राचीदिशाम्बरमिदं रविकान्तिनिष्ठं श्रीमद्विनायक विभो तव सुप्रभातम्। श्रीबाहुदाशुभतरङ्गसुबाहुदत्त सुस्निग्धशीतलकणानपि सङ्गृहीत्य प्राभातवायुरिह यास्यति सेवनाय श्रीमद्विनायक विभो तव सुप्रभातम्। गौरीकराम्भुजसुलालितदिव्यवक्त्र श्रीकण्ठमानसमुदाकरमोदरूप कैलासशैलशिखरस्थितबालभानो श्रीमद्गणेश्वर विभो तव सुप्रभातम्। दूर्वाङ्गुराणि जलजानि सुपुष्पकाणि बिल्वानि पूजनविधौ च सुसज्जितानि नित्यार्चनोत्सुकमदोत्कटवारणास्य श्रीमद्गणेश्वर विभो तव सुप्रभातम्। हृत्कूपमध्यसमुपस्थितचित्स्वरूप कूटस्थतत्त्वमिदमेव हि बोधनेन त्वामत्र भासि विदधासि समस्तशोभान् श्रीमद्गणेश्वर विभो तव सुप्रभातम्। श्रीमुद्गलाक्षमुनिसन्नुतसच्चरित्र वासिष्ठगृत्समदमुक्षऋषीश्वरीड्य वेदोक्तदेवगणमन्त्रगणाधिनाथ श्रीमद्गणेश्वर विभो तव सुप्रभातम्। ऋग्वेदकीर्तितगणाधिपज्येष्ठराज त्वं ब्रह्मणस्पतिरिति प्रकटीकृतोऽसि आधर्वशीर्षमनुमन्त्रितदिव्यमूर्ते श्रीमद्गणेश्वर विभो तव सुप्रभातम्। ब्रह्मादिदेवपरिकीर्तितवेदपाठाः त्वच्छूर्पकर्णकुहरौ प्रविशन्ति देवाः। श्रुत्याधुनैव परिपालय धर्मसङ्घान्। श्रीवल्लभेश भगवन् तव सुप्रभातम्। हेरम्बलम्बजठराद्भुतदिव्यगात्र प्रारम्भपूजनमिदं दयया गृहीत्वा सर्वाशुभानि परिनाशय शर्वपुत्र। श्रीवल्लभेश भगवन् तव सुप्रभातम्। भानूदयेन नहि दृश्यति चन्द्रबिम्बम् तत्पालदेशशशिरेव विभाति नित्यम्। सत्यस्वरूपनिगमागमसन्नुताङ्घ्रे श्रीवल्लभेश भगवन् तव सुप्रभातम्। कालाग्निरुद्रसुतकालनियामकत्वं कालानुकूलफलदोऽसि कलामयोऽसि। कल्याणकारककलाधरशेखरोऽसि श्रीवल्लभेश भगवन् तव सुप्रभातम्। उग्रस्वरूपरिपुनाशक उग्रपुत्र सौम्योऽसि सोमविनुतोऽसि प्रशान्तरूप। सर्वेश सर्वफलकारक शर्वमूर्ते श्रीवल्लभेश भगवन् तव सुप्रभातम्। दारिद्र्यदुःखभयभञ्जन दक्षस्वामी तारुण्यविग्रहधनादिफलप्रदायिन्। लावण्यमञ्जुलकलान्वितरञ्जितास्य हे विघ्ननाथ भगवन् तव सुप्रभातम्। गम्बीजतुष्टगणराजगकारपूज्य गान्धर्वगानपरिवर्तितनादमूर्ते। गाङ्गेयगण्यगणताधिककलास्वरूप श्रीमद्विनायक विभो तव सुप्रभातम्। मूलादिचक्रनिलयाच्युतयोगमूर्ते त्वामादिदेवमनुचिन्त्य तरन्ति भक्ताः। रागादिदोषपरिहारकवेदवेद्य हे विघ्ननाथ भगवन् तव सुप्रभातम्। लक्ष्म्यादिशक्तियुतशक्तिगणेश्वरोऽसि दिव्याक्षरोऽसि शुभमन्त्रविराजितोऽसि। तन्त्रादिभिर्नुतनतेष्टधवल्लभेश हे विघ्ननाथ भगवन् तव सुप्रभातम्। नागोपवीतधरनाथ विनोदचित्त नागास्य नाशितमहाघनातानुरक्ता। आनन्दतुन्दिलतनो बहिरान्तरस्था हे विघ्ननाथ भगवन् तव सुप्रभातम्। भद्रे भवक्त्र नवभद्रदभद्रतेज रुद्रप्रियात्मज मदद्रवशक्तियुक्त। अद्रीशजा मधुरवत्सलता निधान हे विघ्ननाद भगवन् तव सुप्रभातम्। सर्वार्थसिद्धिफलदायक बुद्धिदायिन् विघ्नाद्रिवज्रपरिपूज्य चतुर्धिकाले। भद्रं पदं दिशसि भक्तगणार्थितोऽसि हे विघ्ननाथ भगवन् तव सुप्रभातम्। बालादिभव्यबहुरूपधरोऽसि देव चिन्तामणिस्त्वमसि सर्वफलप्रदोऽसि। त्वन्नाम दिव्यमणिरस्ति जगद्धिताय हे विघ्ननाद भगवन् तव सुप्रभातम्। हे काणिपाकगणराट् तव सुप्रभातम्। ये मानवान् प्रतिदिनं प्रपठन्ति भक्त्या। तानेकविंशतिकुलान् परिपालय त्वम्। इत्थं वदन्ति विबुधाः करुणार्द्रचित्ताः। हे काणिपाकगणराट् तव सुप्रभातम्। ये मानवान् प्रतिदिनं प्रपठन्ति भक्त्या तानेकविंशतिकुलान् परिपालय त्वम्। इत्थं वदन्ति विबुधाः करुणार्द्रचित्ताः। हे काणिपाकगणराट् तव सुप्रभातम्। घोरातिघोरतरजृम्भितलोकताप पापात्मभञ्जनचणौ कलिदोषनाशौ सद्भक्तरक्षणविधौ कृतसन्निवेशौ श्रीविघ्नदेवचरणौ शरणं प्रपद्ये। घोरातिघोरतरजृम्भितलोकताप पापात्मभञ्जनचणौ कलिदोषनाशौ सद्भक्तरक्षणविधौ कृतसन्निवेशौ श्रीविघ्नदेवचरणौ शरणं प्रपद्ये। देवादिदेव परिपूजित दिव्यगन्ध माल्यादिभिर्निरतरञ्जित भानुमन्तौ भक्तानुरक्षणचणौ करुणालवालौ श्रीविघ्नदेवचरणौ शरणं प्रपद्ये। श्रीस्वस्तिकाब्जकलशध्वजमीनचक्रा छत्राङ्कुशासनिसुकल्पकशङ्खयुक्तौ दिव्यातिदिव्यशुभालक्षणलक्षिताधौ श्रीविघ्नदेवचरणौ शरणं प्रपद्ये। नागेन्द्ररूपपरिवर्धिषि गोविभागौ सामान्यरूपपरिपूरितशेषभागौ जीवात्मयुक्तपरमातानुगुरुप्रधानौ श्रीविघ्नदेवचरणौ शरणं प्रपद्ये। केनापि भावमनुभूय दशाविशेषे भक्त्या तानुघाटसमये स्मरणकृतेऽपि सद्यप्रशान्तिफलदानभयप्रदानौ श्रीविघ्नदेवचरणौ शरणं प्रपद्ये। पापाटवीविटकृपीटजाभौ निताय प्रवृद्धकलिकल्मषनाशदीक्षौ श्रीकाणिपाकवरपुणायतले प्रसिद्धौ श्रीविघ्नदेवचरणौ शरणं प्रपद्ये। देवाधिदेवसुकिरीटमणिप्ररोहैर् आरुण्यभावसमलङ्कृतपद्मसाम्यौ दीनाश्रितौघभवतापहर प्रकृष्णा श्रीविघ्नदेवचरणौ शरणं प्रपद्ये। कामादिषड्गुणभुजङ्गमहोग्रकोप पूत्कारघोरतरभावविकारदूरे श्रीविष्णुवाहसदृशौ करुणालवालौ श्रीविघ्नदेवचरणौ शरणं प्रपद्ये। दक्षाध्वरप्रलयकालगणाधिपत्ये कैलासपर्वततपे शिरसि श्रुतीनां दौर्म्यार्घ्यभीकरतरौ गुणीनां प्रसन्नौ श्रीविघ्नदेवचरणौ शरणं प्रपद्ये। आधारपीठनिलयाक्षय नित्यशैव वागीश्वरेश्वर दिगम्बर पूर्णपारतिक आमोदमोदजनकाच्युत विश्वरूप श्रीविघ्नदेवचरणौ शरणं प्रपद्ये। कुक्षिस्थयक्षवरकिन्नरमानवाळिरक्षो गणाध्यकुलपालकज्येष्ठराज ओङ्कारवाद्यकुलभावनवोषधीश श्रीविघ्नदेवचरणौ शरणं प्रपद्ये। मोक्षाक्षभाव्यपदसंस्थितदिव्यरूपा नक्षत्रमण्डलपधे गजरूपनिष्ठा प्रत्यूहपर्वतविधौ परमप्रशस्ता श्रीविघ्नदेवचरणौ शरणं प्रपद्ये। अग्न्यर्कसोमघनकान्तिसमाननेत्र दौर्भाग्यनाशविजयप्रद श्रीप्रदाध्य क्षोणीसुरुद्रममहालयवेदरूप श्रीविघ्नदेवचरणौ शरणं प्रपद्ये। अग्न्यर्कसोमघनकान्तिसमाननेत्र दौर्भाग्यनाशविजयप्रद श्रीप्रदाध्य क्षोणीसुरुद्रममहालयवेदरूप श्रीविघ्नदेवचरणौ शरणं प्रपद्ये। लोककल्याणरूपाय पार्वतीप्रियसूनवे सर्वदेवशरण्याय विघ्नदेवाय मङ्गलम्। लोककल्याणरूपाय पार्वतीप्रियसूनवे सर्वदेवशरण्याय विघ्नदेवाय मङ्गलम्। मान्याय सुप्रदीप्ताय सुरारिघ्नाय मन्त्रिणे शाश्वताय महेशाय विघ्नदेवाय मङ्गलम्। मान्याय सुप्रदीप्ताय सुरारिघ्नाय मन्त्रिणे शाश्वताय महेशाय विघ्नदेवाय मङ्गलम्। भीमाय मेघनादाय हेरम्बाय च शम्भवे लम्बकर्णाय बुद्धाय विघ्नदेवाय मङ्गलम्। भीमाय मेघनादाय हेरम्बाय च शम्भवे लम्बकर्णाय बुद्धाय विघ्नदेवाय मङ्गलम्। कल्याणगुरवे सख्यै सत्यधर्मस्वरूपिणे गणाधीशाय सर्वाय विघ्नदेवाय मङ्गलम्। कल्याणगुरवे सख्यै सत्यधर्मस्वरूपिणे गणाधीशाय सर्वाय विघ्नदेवाय मङ्गलम्। भुवनेशाय शूराय सर्वैश्वर्यप्रदायिने सर्वनेत्राधिवासाय ज्येष्ठराजाय मङ्गलम्। भुवनेशाय शूराय सर्वैश्वर्यप्रदायिने सर्वनेत्राधिवासाय ज्येष्ठराजाय मङ्गलम्। अग्रपूज्याय साराय तप्तचामीररार्चिसे ब्रह्मविद्याधिदेवाय भावगम्याय मङ्गलम्। अग्रपूज्याय साराय तप्तचामीररार्चिसे ब्रह्मविद्याधिदेवाय भावगम्याय मङ्गलम्। हृत्पद्मशायिनेऽपि वक्षसे स्थूलकुक्षये वाणीजिह्वाय धन्याय पूर्णानन्दाय मङ्गलम्। हृत्पद्मशायिनेऽपि वक्षसे स्थूलकुक्षये वाणीजिह्वाय धन्याय पूर्णानन्दाय मङ्गलम्। दूर्वायुग्मप्रियायास्तु शशिकान्तिविकासिने सार्वकालिकरूपाय विघ्नदेवाय मङ्गलम्। दूर्वायुग्मप्रियायास्तु शशिकान्तिविकासिने सार्वकालिकरूपाय विघ्नदेवाय मङ्गलम्। श्रीकाणीपाकसौभाग्य वैभवोपेतमूर्तये मङ्गलानां निवासाय विघ्नदेवाय मङ्गलम्। श्रीकाणीपाकसौभाग्य वैभवोपेतमूर्तये मङ्गलानां निवासाय विघ्नदेवाय मङ्गलम्। ॐ गं गणाधिपतये नमः। ॐ गं गणाधिपतये नमः।